मध्यन्दिने विष्णुररिन्द्रपाणिः। देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम्। दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशो श्रीधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं। दन्दग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः। गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजित प्रियासि। कूष्माण्ड वैनायक यक्ष रक्षो भूतग्रहांश्चूर्णय चूर्णयारिन्। त्वं यातु धान प्रमथ प्रेत मातृ पिशाच विप्रग्रह घोर दृष्टिन्। दरिन्द्र विद्रावय कृष्ण।